भगवः यास्ते सहस्रगमयद्गो नमस्वन्नोतन्दुदाः सहस्राणि सहस्रदा बाहोस्तवहेतयः तासामीशानो भगवत्पराचीनः मुखाकृते सहस्राणि सहस्रसोऽय रुद्रादिभूम्यां तेषागं सहस्रयोजनैव धन्वान् धन्वसे अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि नीलग्रीवाश्रुतिकण्ठः सर्वाः दक्षमाचराः नीलग्रीवाश्रुतिकण्ठादिवगुं रुद्रा उपसृताय वृक्षेषु अस्मिञ्जरः तीर्घग्रीवः विलोहिताय भूतानामधिपतयो विशकाशकबद्धनः यन्नेषु विद्यन्ते पात्रेषु भूतो जनानः य पथाम्बतरक्षायलप्रदाय व्युदः य तीर्थानि प्रसरन्ति सुखावन्तो निशङ्किनः य यतावन्तस्य भूयागुंसस्य दिशो रुद्रः यतस्थिरे तेषागं सहस्रयोजनैव धन्वान् धन्वसे अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि नीलग्रीवाश्रुतिकण्ठः सर्वाधक्षमाचराः नीलग्रीवाश्रुतिकण्ठादिवगुं रुद्रः उपसृताय वृक्षेषु अस्मिञ्जरः नीलग्रीवः विलोहिताय भूतानामधिपतयो विशकाशकबद्धनः ये अन्येषु विद्यन्ते पात्रेषु भूतो जनानो ये पथाम्बतरक्षायलप्रदाय व्युदः तीर्थानि प्रचरन्ति सुखावन्तो निशङ्किनः ये यतावन्तस्य भूयागुंसस्य दिशो